ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीताश्रवणाय सर्वेषां स्वागतम्। इदानीं वयं भगवद्गीतायाः षोडशाध्यायं पठामः। षोडशाध्याये अन्तिमश्लोकः अस्माभिः पठनीयः। अन्तिमश्लोकः चतुर्विंशतितमश्लोकः, त्रयोविंशतितमश्लोकः पठितः। यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिमिति। एतावत्पर्यन्तं श्रीकृष्णेन किमुक्तम्? एतावत्पर्यन्तं किं तत्र आसुरी सम्पत् इति वर्णिता, दैवी सम्पत् इति वर्णिता। अनन्तरं च नरकस्य त्रिविधं द्वारम् इति उक्तवान्। त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः इति। कामः क्रोधस्तथा तथा लोभः तस्मादेतत्त्रयं त्यजेत् इति। कथं कामस्य क्रोधस्य लोभस्य अथवा त्रयाणाम् अथवा त्रिभिः मुक्तिः कथं, विमुक्तिः कथमिति। त्रिभिः अथवा त्रिभ्यः मुक्तिः कथम् इत्युक्ते शास्त्रस्य अनुसरणमेव। शास्त्रे विधिनिषेधात्मकं खलु शास्त्रं। शास्त्रम् इत्युक्ते एतानि कर्माणि कर्तुं योग्यानि, एतानि कर्माणि निषिद्धानि इति विधिनिषेधः वर्तते। विधि तथा च निषेधः इति शास्त्रे वर्तते। एवं शास्त्रस्य विधिं यः उत्सृज्य इत्युक्ते पार्श्वे स्थापयित्वा तत्र त्यक्त्वा अश्रद्धया परित्यज्य यः कामकारतः स्वेच्छया वर्तते, स्वेच्छया शास्त्रम् एकं वदति, अयं जनः अन्यथा वर्तते, एवं यः करोति सः न सिद्धिमवाप्नोति, पुरुषार्थयोग्यतां न प्राप्नोति। पुरुषार्थं न पुरुषार्थः नाम कः? पुरुषार्थो नाम न तु कामपुरुषार्थः, अपि तु धर्म अर्थ काम मोक्ष इति चतुर्विध फलपुरुषार्थसिद्ध्यर्थम् इति वयं सर्वदा वदामः खलु। धर्ममार्गेण एव अर्थः कामश्च, तौ द्वौ अपि धर्ममार्गेण एव सम्पादनीयौ। एवं भवति चेत् एव अस्माकं ज्ञानकक्षायां प्रवेष्टुम् अधिकारः वर्तते। अधिकारः इत्युक्ते योग्यता। अधिकारः इत्युक्ते नाट् अथारिटी, अपि तु योग्यता, एलिजिबिलिटी भविष्यति। तदानीं वयं ज्ञानमार्गे तत्र स्थातुं, ज्ञानकक्षायां स्थातुम् अस्माकम् अधिकारः भवति इति यत्र विषयः। न स सिद्धिमवाप्नोति, अर्थात् चित्तशुद्धिं न प्राप्नोति। यावत्पर्यन्तं चित्तशुद्धिं न प्राप्नोति तावत्पर्यन्तं तत्र योग्यता न भवति। एवं न सुखं न पराङ्गतिं, सुखमपि न भवति। सुखं कथं भविष्यति? न तु धनात्। धनात् यत् सुखं लभ्यते तत् अत्यन्तं एकस्मिन् क्षणे वर्तते, अन्यस्मिन् क्षणे नश्यति इत्येवं भवति। परन्तु वैराग्यजनितसुखं, वैराग्यादिजनितां तृप्तिम् इति अत्र नीलकण्ठव्याख्यायां वर्णितमस्ति। सुखम् इत्युक्ते न तु विषयभोगेन यत् सुखं लभ्यते तत् सुखं न भवति। तत् सुखं दुःखाय अपि भवति। परन्तु वैराग्यादिजनितं जनिता तृप्तिः, या तृप्तिः भवति सा तृप्तिः अत्यन्तं सुखं ददाति। सुखं ददाति, तत्र दुःखस्य अवकाशः न भवति। एवम् इदानीम् अस्माभिः अन्तिमश्लोकः, अस्य अध्यायस्य अन्तिमश्लोकः पठनीयः। श्लोकस्य पठनानन्तरं किञ्चित् अध्यायस्य सारमपि, अध्यायस्य सारविषये अपि किञ्चिदिव चर्चां कुर्मः। इदानीं श्रीनिवासः कृपया श्लोकं पठतु। तथैवाचार्य। तस्माच्छास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ इति एक एव शब्दः, समासः। कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तम् इति एक एव समासः। शास्त्रविधानोक्तं कर्म कर्तुम् इह अर्हसि। एवम् इदानीम् अत्र किं वदति श्रीकृष्णः? ते तव शास्त्रमेव प्रमाणम् इति।
शास्त्रशब्दस्य शङ्कराचार्याः किम् उक्तवन्तः पूर्वश्लोके यः शास्त्रविधिमुत्सृज्य इत्यत्र शास्त्रं नाम वेदः इति उक्तवन्तः। एवमेव परन्तु मधुसूदनः सरस्वतीमहाशयः वेदः तदुपजीवि श्रुतिपुराणादि स्मृतिपुराणादिकम् इत्यपि उक्तवन्तः। मधुसूदनमहाशयः वेदः तदुपजीवि मीन्स् डिपेण्डेण्ट् इति। उपजीवि उपजीव्य उपजीवकभावसम्बन्धः इति शास्त्रेषु वदन्ति। उपजीवि उपजीवि इत्युक्ते डिपेण्डेण्ट्। वेद तदुपजीवि स्मृति स्मृति पुराणादिकम्। अत्र कश्चित् क्लेशः वर्तते, अनन्तरं तद्विषये परिशीलयामः। स्मृतिः इत्युक्ते कीदृशः स्मृतिः स्वीकरणीया अस्माकं चत्वारः न चत्वारिंशत् अधिकाः अथवा त्रिंशदधिकाः त्रिंशदधिकाः न चत्वारिंशत् अधिकाः स्मृतयः सन्ति। का स्मृतिः स्वीकरणीया इत्यपि विचारणीयः। तदनन्तरं पश्यामः। तस्मात् शास्त्रं प्रमाणं ते। प्रमाणं नाम किं? तस्मात् इत्युक्ते कस्मात्? पूर्वश्लोके उक्तं खलु, यस्मात् स्वेच्छाप्रवृत्तिः। यदि कश्चित् कामकारतः वर्तते चेत् पुरुषार्थसिद्धिं न प्राप्नोति इति उक्तं। यस्मात् स्वेच्छया यः कश्चित् वर्तते चेत् पुरुषार्थयोग्यता न भवति इति अत्र उक्तं खलु। तस्मात् इति। तस्मात् ते तुभ्यं शास्त्रं प्रमाणं। प्रमाणं शब्दस्य अर्थं वयं जानीमः। प्रमाणम् इत्युक्ते मा धातोः अर्थं किं? मा इत्युक्ते मेषरिङ्ग् इति। मानम् इत्युक्ते मेषरिङ्ग् एव। प्रमा अत्र मानमिति न, प्रकर्षेण मानमिति न, प्रमायाः करणं प्रमाणमिति। प्रमा शब्दस्य अर्थः कः? वेदान्तशास्त्रे प्रमा शब्दस्य यथार्थज्ञानं प्रमा इति उक्तं खलु। यथार्थज्ञानमेव प्रमा। प्रमायाः करणं प्रमाणम् इति तत्र निर्वचनं, न तु प्रकर्षेण मानमिति न। मा धातोः यद्यपि एवम् अर्थः वर्तते, अत्र प्रमा इति शब्दः प्रमायाः करणम् अर्थात् यथार्थज्ञानस्य साधनमिति। यथार्थज्ञानस्य साधनं किम्? अर्थात् वस्तुतत्त्वम् एवमेव अस्ति इति ज्ञातुं साधनं किम् इत्युक्ते वेदः एव साधनम् इति अत्र विषयः। एवं कार्याकार्यव्यवस्थितौ कार्यम् अकार्यम् इत्युक्ते किम्? कर्तव्यम् अकर्तव्यम् इति, अथवा यत् कर्तुं शक्यते यत् कर्तुम् अयोग्यमस्ति इति। कार्यम् इत्युक्ते विधिः, अकार्यम् इत्युक्ते निषेधः। कार्याकार्यस्य व्यवस्थितिः व्यवस्था वर्तते। कार्याकार्यस्य व्यवस्था कार्याकार्ये कार्यं च अकार्यं च कार्याकार्ये। कार्याकार्ययोः व्यवस्थितिः कार्याकार्यव्यवस्थितिः। कार्याकार्यव्यवस्थितौ इत्युक्ते तत्र सप्तमी विभक्तिः एवं भवति। एवं कार्याकार्यव्यवस्थितौ इत्युक्ते कर्तव्यं किम् अकर्तव्यं किम् इत्यस्यां व्यवस्थायाम् इति। इत्यस्यां व्यवस्थायाम् अथवा व्यवस्था इत्युक्ते स्ट्रक्चर्, आङ्ग्लभाषायां स्ट्रक्चर् इति वक्तुं शक्नुमः। इत्येवं किं कार्यं किम् अकार्यं किं, विधिः कः निषेधः, कः निषेधः कः इति तत्र व्यवस्था वर्तते खलु। एवं तस्यां व्यवस्थायाम् एवं शास्त्रं प्रमाणं। कार्याकार्यव्यवस्थितौ ते तव शास्त्रं प्रमाणम्। एवं शास्त्रविधानोक्तं ज्ञात्वा। शास्त्रविधानम् इति शब्दस्य शङ्कराचार्याः किं वदन्ति? शास्त्रेण विधिः इत्युक्ते विधानं। विधानं शब्दस्य अर्थः विधिः इति। विधानम् इत्युक्ते धा धातुः खलु, धा विधानम् इति। धा धातोः निष्पन्नः शब्दः विधानम् इति। विधानम् इत्युक्ते विधिः इत्येव। शास्त्रविधानोक्तम् इत्युक्ते शास्त्रेण विधानं। शास्त्रेण यत् उक्तं, शास्त्रेण यत् विहितं तदेव शास्त्रविधानमिति। शास्त्रविधानोक्तं शङ्कराचार्याः किं लिखन्ति? विधिः विधानं, शास्त्रेण विधानं शास्त्रविधानम् इति। एवं कुर्यात् न कुर्यात् इत्येवं लक्षणमिति। कुर्यात् न कुर्यात् इति वयं पश्यामः खलु, वेदेषु वा अन्यत्र वा वयं पश्यामः खलु। तेषु वाक्येषु एवं विधिः किं भवति, कः भवति, निषेधः कः भवति इति। एवं शास्त्रविधानोक्तं शास्त्रेण यत् शास्त्रविधानं। विधि इत्युक्ते इञ्जङ्क्षन् इति आङ्ग्लभाषायां वदामः। इञ्जङ्क्षन् एवं करणीयम् इति। इञ्जङ्क्षन् नेगेटिव् अपि भवितुमर्हति। एवं न करणीयम् इति तदपि इञ्जङ्क्षन् एव भवति। ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इह अर्हसि।
अत्र नीलकण्ठव्याख्यायाम् एकं वाक्यं वर्तते, पश्यामः। नीलकण्ठव्याख्यायां ते लिखन्ति, अत्र ते लिखन्ति, अन्यथा अग्निहोत्रादिना तदुल्लङ्घने प्रतिसमाधानम् अग्निहोत्रादि अकरणे अयं दोषः तत्परिहारार्थमिदं पुरुषाधिकं प्रायश्चितम्। अत्र अस्य एवमर्थः, वेदेषु अनेकानि कर्माणि उक्तानि खलु। उक्तानाम् अथवा विहितानां कर्मणाम् अकरणे प्रत्यवायः इत्यपि वर्तते। अकरणे प्रत्यवायः इति शास्त्रवाक्यं वर्तते। उदाहरणतया सन्ध्यावन्दनं वर्तते। सन्ध्यावन्दनम् इति नित्यकर्म। नित्यकर्मणः अकरणे प्रत्यवायः। प्रत्यवायः इत्युक्ते नेगेटिव् एफेक्ट्। प्रति अव अय इति, प्रति प्लस् अव प्लस् अय, प्रति प्लस् अव प्लस् अय गतौ इति। प्रत्यवायः इत्युक्ते डौन्फाल्, डौन्वर्ड् मूव्मेण्ट् इति प्रत्यवायः इत्युक्ते नेगेटिव् एफेक्ट्। अकरणे प्रत्यवायः भवति खलु। अतः प्रायश्चित्तार्थं कानिचन कर्माणि भवन्ति, प्रायश्चित्तार्थकर्माणि भवन्ति। अथवा निषिद्धकर्मण विहितस्य कर्मणः अकरणात् प्रत्यवायः, निषिद्धकर्मणः करणादपि पाप प्रसक्तिः, निषिद्धकर्मणः करणात् अपि पापस्य प्रसक्तिः। तन्निवारणाय अगेन् प्रायश्चित्तकर्माणि भवन्ति। एवं प्रायश्चित्तकर्माणि भवन्ति इति ते लिखन्ति तत्र नीलकण्ठव्याख्यायाम्। एवं ज्ञात्वा शास्त्रविधानोक्तं कर्म, अत्र अर्जुनस्य कर्म किं? स्वधर्मः। स्वधर्मः इत्युक्ते युद्धमेव अर्जुनस्य कर्म। कर्म कर्तुम् इह अर्हसि। इह इति शब्दस्य अत्र शङ्कराचार्याः किं लिखन्ति? इह इति शब्दस्य कर्म कर्तुम् इह इति शब्दः अपि अत्यन्तं मुख्यः शब्दः। इह इति कर्माधिकारभूमिप्रदर्शनार्थम् इति शङ्कराचार्याः लिखन्ति। कर्माधिकारभूमिप्रदर्शनार्थं। कर्माधिकारभूमिः इत्युक्ते कः? कर्म कर्म कर्तुम् अवकाशः कुत्र लभ्यते? शूकरजन्मनि न लभ्यते। गार्धवजन्मनि कर्म कर्तुम् अवकाशः न लभ्यते। एवम् अत्र कर्म कर्तुम् अधिकारः कुत्र लभ्यते इत्युक्ते मनुष्यजन्मनि एव उत्तमं कर्म वा अधमं कर्म वा कर्तुम् अवकाशः वर्तते। अतः मनुष्यजन्म एव कर्मभूमिः इति पुनः पुनः अस्माभिः ज्ञातव्यम्। कुत इति चेत् बहवः जनाः एवं वदन्ति, पौराणिकाः, ओ अस्माकं भारतदेशः पुण्यभूमिः, अयं भारतभूमिः पुण्यभूमिः। यः कश्चित् अमेरिकायां तिष्ठति चेत् सः किमपि तपः करोतु, किमपि वा करोतु, कर्मणां फलं न भविष्यति। अमेरिका इत्यादि देशाः सर्वे अपि भोगभूमयः। तत्रापि महान् क्लेशः वर्तते। इदानीम् अमेरिकायां जनाः अत्यन्तं पीडाम् अनुभवन्तः सन्ति। परन्तु पौराणिकाः एतावत्पर्यन्तम् अस्माकं जनानां तुष्टिः एवमेव आसीत्। ओ तत्र गत्वा जनाः अत्यन्तं सुखम् अनुभवन्ति इति। तत्र किम् अमेरिका भोगभूमिः, भारतदेशः एव, अस्माकं देशः एव, भरतखण्डः एव कर्मभूमिः इति वदामः चेत् पाकिस्तान् अपि कर्मभूमिः एव, भरतखण्डे एव भागः खलु। अफ्गानिस्तान् अपि भरतखण्डे वर्तते, सापि कर्मभूमिः एव इत्येवं वक्तव्यं भवति। कर्मभूमिः इत्युक्ते कर्म कर्तुं योग्यं जन्म इत्येव अत्र अर्थः। बहुषु प्रदेशेषु एवमेव दर्शितमस्ति। अत्रापि शङ्कराचार्याः स्पष्टं लिखितवन्तः, कर्माधिकार भूमिप्रदर्शनार्थम् इति। अत्र नीलकण्ठन मधुसूदनसरस्वती व्याख्यायामपि एवमेव लिखन्ति। इह कर्माधिकारभूमौ इति ते लिखन्ति। इह कर्माधिकारभूमौ इति ते लिखन्ति। शङ्करानन्दव्याख्यायामपि इह इत्युक्ते कर्मभूमौ इत्यपि लिखन्ति। अतः कर्मभूमिः इत्युक्ते मनुष्यजन्म एव कर्मभूमिः इति अस्माभिः ज्ञातव्यम्। कर्म कर्तुम् इह अर्हसि। अनेकाः भूमयः सन्ति। भूमि इत्युक्ते लेवल्। अनेकाः भूमयः सन्ति। तासु सर्वासु भूमिषु मनुष्यजन्म एव उत्तमा इति न, योग्या भूमिः। एका एव भूमिः योग्या भूमिः। तत्र देवाः अपि किमपि कुर्वन्ति इत्यपि देवताधिकरणे तत्र वयं पश्यामः। वेदान्तशास्त्रं यदि वयम् अग्रे गच्छामः चेत् देवतालोके अपि तत्र ज्ञानप्राप्तये साधनानि भवन्ति। ते अपि कानिचन कर्माणि कुर्वन्ति, उपासनादिकानि कुर्वन्ति इति तत्र वयं पश्यामः।
परन्तु कर्मभूमिः इत्युक्ते मुख्यरूपेण देवतालोकः वर्तते वा न वा इति वयं प्रूफ् न कर्तुं दातुं न शक्नुमः। अतः मनुष्यलोकस्य विषये वयं प्रूफ् दातुं शक्नुमः। एवं कर्म कर्तुम् इह अर्हसि, त्वम् अर्हसि इत्युक्ते त्वया करणीयमित्येव। अर्हसि इत्युक्ते अर्हता वर्तते इति न, त्वया करणीयमेव इति। एवं अस्य अध्यायस्य समाप्तिः अस्ति। अत्र वयम् ओं तत्सदिति तत् वाक्यं स्मृतम्। ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे किं दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः इति तत्र विषयः। इदानीम् अध्यायस्य सारः द्रष्टव्यः। अध्यायस्य सारः कीदृशः इत्युक्ते किम् अत्र प्रारम्भतः वयं स्वीकुर्मः चेत् पुनः एकवारं स्मरामः चेत् दैवी सम्पत् इत्युक्ते या सम्पत् अध्यात्ममार्गे अस्माकम् उपयोगी भवति सा सम्पत् दैवी सम्पत् इति। या सम्पत् अध्यात्ममार्गे अवष्टम्भः अथवा विघ्नः भवति, विघ्नं करोति, सा सम्पत् आसुरी सम्पत् इति स्थूलरूपेण एवं वर्तते। एवमेव दैवी सम्पत् इत्युक्ते सम्पादनाय दैवी सम्पत्, तत्र भगवान् अपि वदति खलु दैवी सम्पत् विमोक्षाय निबन्धाय आसुरीमता इति वदन्ति। दैवी सम्पत् विमोक्षाय, दैवी सम्पदेव यदि अस्माकं श्रद्धा इत्यादि गुणाः वर्तन्ते चेत् वयम् अग्रे गन्तुं शक्नुमः। यदि दैवी सम्पत् नास्ति चेत् अग्रे गन्तुं न शक्नुमः। एवम् अतः दैवी सम्पत् इत्युक्ते सम्पादनाय, आसुरी सम्पत् इत्युक्ते वर्जनाय इति ज्ञातव्यमस्ति। अनन्तरं च आसुरी सम्पत् कीदृशी भवति? प्रथमं दैवी सम्पत्। दैवी सम्पद् विषये अध्यायस्य प्रथमश्लोकत्रयम् अभयं सत्त्वसंशुद्धिः इत्यारभ्य कति गुणाः, 26 गुणाः अत्र उक्ताः। 26 गुणाः तत्र उक्ताः। अभयं सत्त्वसंशुद्धिः, ज्ञानयोगव्यवस्थितिः, दानं दमः यज्ञः स्वाध्यायः तपः आर्जवम् इत्यादि गुणाः 26 गुणाः तत्र वर्णिताः खलु। अनन्तरं किम्? अनन्तरं केवलम् अध्यायसमाप्तिपर्यन्तम् आसुरगुणानामेव वर्णनं वर्तते। एवं अत्र विषयः। इदानीम् अत्र अस्मिन् अध्याये वयं किं पश्यामः? समाजे अस्माकं परितः ये जनाः, विविधाः जनाः दृश्यमानाः सन्ति, तेषां सर्वेषामपि तत्र परिशीलनं वर्तते। अस्माकमपि परिशीलनं वर्तते, न केवलम् अन्येषां जनानां परिशीलनं, परन्तु अस्माभिः अन्ये जनाः अयम् आसुरी सम्पदा युक्तः वा अथवा दैवी सम्पदा युक्तः वा इति परीक्षणं समयस्य किं क्षेपणमेव, कालक्षेपणमिति वदामः खलु, समयस्य क्षेपणमेव भवति। अत्र अस्य अध्यायस्य उद्देशः कः? अस्माभिः आत्मपरिशीलनं करणीयम् इत्येव खलु। अस्माभिः वयं कस्मिन् स्तरे स्थिताः स्मः इदानीमिति, वयं कस्मिन् स्तरे इत्युक्ते विच् लेवल्, कस्मिन् स्तरे वयम् इदानीं स्थिताः स्मः इति आत्मनः परिशीलनं कर्तुमेव एतत् सर्वमपि वर्णितमस्ति। न तु अन्येषां गुणगणनार्थं न, अथवा अन्येषां छिद्रदर्शनार्थम् इत्युक्ते फैण्डिङ्ग् लूप् होल्स् इति वदामः खलु, अन्येषां छिद्रदर्शनार्थं न, परन्तु अस्माकं लूप् होल्स् कुत्र भवन्ति इत्येवं दर्शनार्थम्। अत्र किं पूर्वाध्यायैः यदि पूर्वाध्यायैः इत्युक्ते भगवद् आरम्भादारभ्य प्रथमाध्यायात् अथवा द्वितीयाध्यायादारभ्य ये अनेके विषयाः उक्ताः खलु, तैः सह सङ्गतिः इत्युक्ते कनेक्षन् इति वदामः खलु, सङ्गतिः कीदृशी इति पश्यामः चेत् सर्वत्र अनेकानि कर्माणि उक्तानि। सर्वेषु अध्यायेषु विविधानि कर्माणि उक्तानि खलु। कर्मयोगे अपि कर्मयोगः करणीयः। कर्मयोगः इत्युक्ते किं तत्र ईश्वरार्पणबुद्ध्या कर्म करणीयं। कर्म इत्युक्ते स्वधर्मः आचरणीयः इति उक्तं, परन्तु तत्रापि रागद्वेषयोः अवकाशः वर्तते एव। कर्म करोति, ईश्वरार्पणबुद्ध्या कर्माणि करोति, परन्तु अनेकानि अन्यानि कर्माणि अपि भवन्ति लोके। तत्र बहुषु विषयेषु तत्र रागः द्वेषः इत्यादीनि भवन्ति।
एवमेव यज्ञानाम् आचरणसमये अपि यज्ञानाम् आचरणसमये कीदृशी आसुरी सम्पत् भवितुमर्हति इति वयम् अस्माभिः अस्मिन् अध्याये दृष्टम्। अहं यक्ष्ये दास्यामि मोदिष्ये अहं कर्तुं शक्नोमि एवं कर्तुं शक्नोमि एवं कर्तुं शक्नोमि इति अत्र दम्भः अत्र प्रदर्शितः खलु। अतः यज्ञानामाचरणसमये अपि अनेके जनाः याज्ञिकाः सन्ति, यज्ञानाम् आचरणं कुर्वन्ति, अत्यन्तं दम्भेन स्वर्णकङ्कणानि गृहीत्वा स्वर्ण किं पाद किं तत्र वदति तानपि धृत्वा दम्भेन तत्र गच्छन्ति जनाः, एवं भवन्ति खलु। तानि सर्वाण्यपि अत्र अस्मिन् अध्याये वर्णितानि इति। अत्र यज्ञानां करणे अपि कीदृशी भावना मनसि कीदृशी भावना भवितव्या इत्यादिकमपि। अनन्तरं च योगाभ्यासं करोति, तदनन्तरं च ध्यानाभ्यासं करोति। एवमेव भक्तौ अपि मत्सदृशः भक्तः नास्ति इति महान्तः जनाः चिन्तितवन्तः। महान्तः जनाः इत्युक्ते नारदं महर्षि देवर्षि नारदः वर्तते। नारदस्यापि काचित् कथा वर्तते, तथ्यं वा कल्पितं वा वयं न जानीमः, परन्तु कथा वर्तते। ओ मत्तः उत्कृष्टः भक्तः नास्ति इति नारदः चिन्तितवान् इति। अनन्तरं च श्रीकृष्णः तस्य तां भावनां अपनेतुं तत्र कुत्रचित् नयति, नारदं कुत्रचित् नयति। तत्र कस्मिंश्चित् ग्रामे कश्चित् कृषकः कृषीवलः तत्र कृषिकार्यं कुर्वन् आसीत्। एवं सा कथा वर्तते। एवं भक्तौ अपि किं सात्विक तत्र अहङ्कारस्य अवकाशः वर्तते, प्रसक्तिः वर्तते। एवं सर्वत्र सर्वासु अथवा सर्वेषु कर्मसु अपि अथवा सर्वासु अवस्थासु अपि अस्माभिः आत्मपरिशीलनं करणीयं भवति इति अत्र अस्य श्लोकस्य अर्थः अथवा उद्देशः। पूर्वाध्यायेषु यानि यानि कर्माणि उक्तानि तेषां कर्मणां शुद्ध्यर्थम् इति वक्तुं शक्नुमः। तेषां सर्वेषां कर्मणां शुद्ध्यर्थं अनेकानि कर्माणि क्रियमाणानि सन्ति, तेषां शुद्ध्यर्थम् इत्युक्ते यया भावनया तानि कर्माणि करणीयानि तया भावनया एव करणीयानि। अन्यथा कुर्मः चेत् तेषां कर्मणां फलं न भवति इत्येव। इदानीं वयं श्लोकस्य निर्माणं पश्यामः चेत् श्लोकस्य सप्तमश्लोकादारभ्य नवमश्लोकपर्यन्तं केवलं तामसप्रवृत्तिः। सप्तमश्लोकादारभ्य आसुरी प्रकृतेः वर्णनं कृतं खलु। सप्तमश्लोकादारभ्य सप्तमश्लोकः एवमस्ति: प्रवृत्तिञ्च निवृत्तिञ्च जना न विदुरासुराः न शौचं नापि च आचारः न सत्यं तेषु विद्यते। एवमेव असत्यम् अप्रतिष्ठन्ते ते सर्वे अपि नास्तिकाः एव। नास्तिकाः एतां दृष्टिम् अवष्टभ्य नष्टात्मानः अल्पबुद्धयः उग्रकर्माणः भवन्ति इत्येवं सर्वमपि वर्णितं खलु। तत्सर्वमपि तामस तमोगुण प्रधान विषयः। तमोगुणः एव तत्र प्रधानः। तत्र त्रिषु श्लोकेषु अपि केवला तामसी प्रवृत्तिः तत्र दृश्यते। अनन्तरश्लोकेषु अनन्तरं चतुर्षु श्लोकेषु वा पञ्चषु श्लोकेषु वा दशमश्लोकादारभ्य काममाश्रित्य दुष्पूरं न अत्रापि तामसः एव। अत्र रजोगुणस्य आविर्भावः। अत्र काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा असद्ग्रहान् इत्युक्ते अत्र नीलकण्ठव्याख्यायां किं मद्यमांसादिसापेक्षाणि व्रतानि इति उक्तं। मद्यमं अर्थात् तान्त्रिकव्रतानि इत्यादीनि सर्वाण्यपि कुर्वन्ति इति। केवलं शक्तेः सम्पादनार्थम् इति तत्र वर्णितः खलु। अतः दशमश्लोकादारभ्य चतुर्दशश्लोकपर्यन्तं किं करोति सः? अहं यज्ञं न कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेन अर्थसञ्चयान् इदमद्य मया लब्धम् एवम् अद्य इदं प्राप्तवान्, श्वः अन्यत् अपि प्राप्स्यामि, इदमिदानीं मम समीपे अस्ति, श्वः अन्यदपि भविष्यति
इति तस्य भावना भवति। असौ मया हतः शत्रुः, शत्रूणां हननविषये अपि तेषां टैम् टेबल् वर्तते, अथवा टु डू थिङ्ग्स् रूपेण शत्रुहननविषये अपि तेषां तत्र टैम् टेबल् भवति। असौ मया हतः शत्रुः हनिष्ये च अपरान् अपि इत्येवम्। पञ्चदशश्लोकादारभ्य किञ्चिदिव सत्त्वगुणस्यापि लेशः तत्र वर्तते। किं वर्तते तत्र? यक्ष्ये दास्यामि मोदिष्ये, तत्र यागादिकं इत्युक्ते यागेन अथवा यज्ञानां करणेन अन्यान् जनान् अथवा शत्रून् अहं परिभविष्यामि, ऐ विल् डिफीट् देम्, ऐ विल् काङ्कर् देम् इत्येवं भावना वर्तते। अर्थात् यज्ञानाम् आचरणं करणीयम् इति काचित् भावना वर्तते। अतः सत्त्वगुणस्य किञ्चित् लेशः वर्तते, अत एव यज्ञकरणे प्रसक्तः अस्ति। अनन्तरं च आत्मसम्भाविताः स्तब्धाः यजन्ते नाममात्रयज्ञैः कुर्वन्ति ते सोमयाजी इत्यादि नाममात्रसम्पादकैः इति अत्र मधुसूदनसरस्वती व्याख्यायां वर्तते। अहं सोमयाजी इति तत्र सर्वत्र ख्यापयितुं शक्नोमि। यदि अहं सोमयागम् आचरामि अथवा अनुतिष्ठामि तर्हि सर्वत्र सोमयाजी इति न केवलम् अहं, मद्वंशीयाः अपि, मद्वंशीयाः सर्वे अपि सोमयाजी इत्येव नाम धारणं कुर्वन्ति। नामधारी ब्राह्मणाः एव भवन्ति इति। अनन्तरं च अनन्तरश्लोके अपि एवमेव अहङ्कारं बलं दर्पं कामं क्रोधं च संस्थिताः इत्येवं तत्र किञ्चिदिव सत्त्वगुणस्य लेशः अपि वर्तते इति। अत्र त्रिविधाः असुराः तत्र दर्शिताः। किं तत्र तमोगुणप्रधानाः असुराः, यथा वयं तत्र देवी सप्तशत्यां वयं पश्यामः। देवी सप्तशत्यां प्रथमकथायां किं पश्यामः? तत्र तामस तामस गुणप्रधानाः असुरौ, तं प्रधानौ असुरौ तत्र मधुकैटभौ तत्र स्तः खलु। कामप्रधानौ कामन तमोगुणप्रधानौ तौ। अनन्तरं च रजोगुणप्रधानाः कुत्र दृश्यन्ते? द्वितीयकथायां दृश्यन्ते। द्वितीयकथायाम् अत्र महिषासुरः, तस्य अनुचराः, चिक्षुरः इत्यादि जनाः तत्र दृश्यन्ते। एवमेव तृतीयकथायां तत्र किञ्चित् सत्त्वस्यापि तत्र प्रवेशः वर्तते। अत एव शुम्भः निशुम्भः तत्र देवीं काङ्क्षन्ति, मां परिणय इत्येवं वदन्ति। अर्थात् देवी इत्युक्ते तत्र ब्रह्मज्ञानस्वरूपिणी खलु। अहं याज्ञिकः अथवा अहम् एवं सत्कर्माणि कृतवान्, अहमेव तत्र अधिकारी इति ते चिन्तयन्ति खलु। अत एव शुम्भः निशुम्भः तत्र रक्तबीजः इत्यादि सर्वं धूम्रलोचनः इत्युक्ते याज्ञिकाः एव धूम्रलोचनः इत्युक्ते। एवं धूमधूम्रायिताक्षाः इति भागवते अपि श्रीमद्भागवते अपि तेषां वर्णनं वर्तते। तेषां बुद्धयः अपि धूमेन आविष्टाः इति। तेषां बुद्धयः अपि यज्ञानि कर्म कृत्वा तेषां बुद्धयः अपि धूमेन आवृताः इति तत्र वर्णनं वर्तते। एवं त्रिविधाः असुराः तत्र अस्मिन् अध्याये दृश्यन्ते। अनन्तरं च अध्यायस्य अन्तिमश्लोकद्वये किमुक्तं? शास्त्रस्य प्रामाण्यम् उक्तम्। श्लोकद्वये किं यः शास्त्रविधिमुत्सृज्य त्रयोविंशतितमश्लोके, एवमेव चतुर्विंशतितमश्लोके तस्मात् शास्त्रं प्रमाणन्ते इति उक्तम्। अर्थात् शास्त्रस्य प्रामाण्यं, शास्त्रम् इत्युक्ते किम् इति तत्र किञ्चिदिव चर्चितम् अस्माभिः। पुनः किञ्चिदिव परिशीलयामः चेत् शास्त्रं नाम वेदः इत्येव स्वीकर्तुम् उत्तममस्ति। अथवा इतिहासेषु न इतिहासयोः, रामायणे महाभारते, महाभारतम् इत्युक्ते पञ्चमवेदः इति स्वीकृतं खलु। स्वीकृतः पञ्चमवेदः इति स्वीकृतः खलु। तो यत् महाभारते यानि उक्तानि तत्र तत् स्वीकर्तुं शक्यते। परन्तु अन्य स्मृतिषु स्मृतिग्रन्थाः अनेके सन्ति। एकस्यां स्मृतौ एकः विषयः वर्तते, अन्यस्यां स्मृतौ स एव विषयः अन्यथा वर्ण्यते। किं स्वीकर्तव्यम् इति तत्र प्रश्नः उदेति।
सत्यं समय किं देशकाल परिस्थितीनाम् अनुसारेण स्मृतयः अपि भिन्नाः भवन्ति इति तत्र स्वीकृतमेव। देशस्य कालस्य प्रभावेन स्मृतयः भिन्नानि भवन्ति इति स्वीकृतमेव। परन्तु वेदे या दृष्टिः वर्तते, या विजन् इति वदामः, वेदेषु या भावनाः वर्तन्ते, सर्वात्मभावना इत्यादीनि सर्वदा तत्र भवितव्यानि एव। सर्वात्मभावः इति कुतैवे एव भवतु, कलियुगे न भवतु इति न एवं न भवति खलु। अतः स्मृतयः कीदृशाः स्मृतयः इति वयं वक्तुं न शक्नुमः। उदाहरणतया यदि वयं मनुस्मृतिं पश्यामः चेत्, मनुस्मृतिः इति भारतीयजनानां प्रमाणग्रन्थः इति केन निरूपितमस्ति? विलियम् जोन्स् इति महाशयेन निरूपितमासीत्। विलियम् जोन्स् भारतीयानां कः प्रमाणग्रन्थः इति प्रश्नः तदानीम् उत्पन्नः। अतः सः किम् उक्तवान्? ओ, मनुस्मृतिः प्रधानग्रन्थः, प्रमाणग्रन्थः इत्युक्तवान्। तदानीं किम् अभवत्? अनेकाः प्रतयः आनीताः। यदा मनुस्मृतेः परिशीलनं कुर्वन् आसीत् विलियम् जोन्स्, तदानीं तस्य समीपे 30 प्रतयः बहुषु प्रदेशेषु आगताः इति पैट्रिक् ऑलिवेल् इति इंडोलॉजिस्ट वर्तते। पैट्रिक् ऑलिवेल् इति सः लिखति, अनेकाः प्रतयः तत्र आसन्। तत्र का प्रतिः, कः ग्रन्थः तत्र प्रमाणरूपेण स्वीकरणीयः? एकस्मिन् ग्रन्थे एकविधः वर्तते। केचन श्लोकाः तत्र तेषां सामान्यरूपेण वर्तन्ते, केचन श्लोकाः। परन्तु केषुचित् ग्रन्थेषु अधिकश्लोकाः वर्तन्ते, केषुचित् ग्रन्थेषु न वर्तन्ते। अतः विलियम् जोन्स् तस्य उद्देशः कः आसीत्? उद्देशः इत्युक्ते एजेण्डा कः आसीत्? पाश्चात्यसंस्कृतेः औन्नत्यं ख्यापयितुम्। अस्माकं ब्रिटिश् संस्कृतिः एव उत्तमा संस्कृतिः इति तस्य औन्नत्यं ख्यापयितुम्। एवमेव भारतीयसंस्कृतेः न्यूनत्वं ख्यापयितुम्। स एव तस्य उद्देशः अथवा एजेण्डा आसीत् खलु। अतः किम् अकरोत्? ये श्लोकाः उपयुक्ताः, ताः श्लोकाः, ते श्लोकाः तत्र स्वीकृताः इति इत्यपि वयं भावयितुं शक्नुमः। अतः केचन पण्डिताः एवमपि वर्णयन्ति, अधुना ब्रिटिश् जनानाम् अथवा पाश्चात्यानाम् आगमनानन्तरमेव अस्माकं ग्रन्थानां प्रचुरणमासीत् खलु, तावत्पर्यन्तं प्रचुरणं नासीत्। अतः एतैः परिशीलिताः ग्रन्थाः के आसन् इति वयम् इदानीं न जानीमः। प्रायः ते ग्रन्थाः तत्र ब्रिटिश् म्यूसियम् लण्डन् मध्ये वर्तन्ते इति प्रायः तत्र वर्तन्ते इति चिन्तयितुं शक्यते। एवम् अनन्तरं च यः ग्रन्थः मनुस्मृतिः इति इदानीम् उच्यते, सः ग्रन्थः विलियम् जोन्स् मनुस्मृतिः, न तु ओरिजिनल् इत्युक्ते यथार्थ मनुस्मृतिः इति न वक्तुं शक्नुमः। विलियम् जोन्स् मनुस्मृतिः इति केचन जनाः वर्णितवन्तः। तत्र उदाहरणतया इदानीं एकं श्लोकं पश्यामः चेत्, शूद्रेभ्यः कीदृशम् अन्नं दातव्यम् इत्यत्र मनुस्मृतौ एवम् एकः श्लोकः वर्तते। उच्छिष्टम् अन्नं दातव्यम्, जीर्णानि वसनानि च। उच्छिष्टमन्नं शूद्रेभ्यः उच्छिष्टं यत् भुक्तशेषं यत् अन्नं भवति तद् भुक्तशेषम् अन्नं दातव्यम्। एवमेव जीर्णानि वसनानि, अस्माभिः बहुकालं यावत् अस्माभिः धृतानि एव, अनन्तरं तेभ्यः दत्तानि इति। अन्ये जनाः वर्तन्ते, चण्डालेभ्यः वासांसि मृतचेलानि, भिन्नभाण्डेषु भोजनम्। अर्थात् मृतशैलानि इत्युक्ते शवानाम् उपरि यानि वस्त्राणि भवन्ति, तानि वस्त्राणि तेभ्यः दातव्यानि। पात्रेषु अपि अन्नं न दातव्यं। भिन्नभाण्डेषु इत्युक्ते यत् यदा भाण्डं भिन्नं भवति तदानीं कपालाः इति वदामः, ब्रोकन् पाट्स्, तेषु दातव्यम् इति। पुनः तेषां प्रयोजनं न कश्चित् कुर्यात् इति तत्र भावना आसीत्। एवम् एतादृशाः श्लोकाः किं वदन्ति? एतादृशेषु श्लोकेषु
नो भारतदेशे एवं केचन जनाः उत्तमवर्णे जाताः आसन्। उत्तमवर्णे इति न, अग्रवर्णेषु जाताः आसन्। ते अन्यान् जनान् एवं पीडितवन्तः इति ख्यापयितुमपि एते श्लोकाः तत्र अत्यन्तम् उपयुक्ताः भवन्ति। अतः एते श्लोकाः प्रक्षिप्ताः वा मनुना लिखिताः वा इति वयं न वक्तुं शक्नुमः। मनुना एतादृशाः श्लोकाः कुत्रचित् सन्ति, मधुस्मृतौ सन्ति, अन्यस्मृतिषु अपि सन्ति। परन्तु अ, अस्माकं ऋषयः, तेषां ये जनाः वेदाध्ययनं कृतवन्तः, वेदेषु या उत्कृष्टा अ, उदारभावना वर्तते, सा भावना तेषां मनसि स्थिता आसीत्। सर्वात्मभावना इति सर्वत्र वेदेषु दृश्यते। एवमेव विश्वरूप उपासनम् इत्यादिकं सर्वत्र दृश्यते वेदेषु, अस्माकं भारते, श्रीमद्भागवते अपि। एवं तादृशाः ऋषयः एवं लिखितवन्तः इति कथं वक्तुं शक्नुमः? अतः श्रुति इत्युक्ते अथवा शास्त्रम् इत्युक्ते वेदः तत्र स्वीकर्तुं शक्नुमः। तत्र न कश्चित् आक्षेपः अथवा संशयः। महाभारतं स्वीकर्तुं शक्नुमः, एवमेव भागवतं स्वीकर्तुं शक्नुमः, रामायणं स्वीकर्तुं शक्नुमः। पुराणानि अहं न पठितवान्, अतः वक्तुं न शक्नोमि। प्रायः कानिचन प्राचीनपुराणानि वयं स्वीकर्तुं शक्नुमः इति मन्ये। अत्र पुराणानां विषये वयं वक्तुं न शक्नुमः। पुराणानि अत्यन्तं विरलाः जनाः पठितवन्तः इति कारणात्। एवम् अत्र अस्मिन् अध्याये अस्माकं सर्वेषां कर्मणां परिशीलनम् अस्माभिरेव करणीयम् इति अत्र विषयः। न तु अन्येषां कर्मसु छिद्रदर्शनम् अत्र न उद्दिष्टः, परन्तु अस्माकं कर्मसु, अस्माकं यानि कर्माणि क्रियमाणानि सन्ति, तेषां कर्मणां शुद्ध्यर्थम् इति अत्र विषयः। इदानीं समापयामः। कश्चन प्रश्नः वर्तते वा? धन्यवादः आचार्य। प्रश्नः नास्ति आचार्य। हरिः ओम् तत्सत्।